श्रीमद्वाल्मीकि रामायणम् अयोध्याकाण्डम् एकषष्टितमः सर्गः। वनं गते धर्मरते रामे रमयतां वरे कौसल्या रुदती च आर्ता भर्तारमिदमब्रवीत्। यद्यपि त्रिषु लोकेषु प्रतितं ते महद्यशः स अनुक्रोशः वदान्यश्च प्रियवादी च राघवः। कथं नरवरश्रेष्ठ पुत्रौ तौ सह सीतया दुःखितौ सुखसमृद्धौ वने दुःखं सहिष्यतः। सा नूनं तरुणी श्यामा सुकुमारी सुकोचिता कथम् उष्णं च शीतं च मैथिली विसहिष्यते। भुक्त्वा अशनं विशालाक्षी सूपदंशान्वितं शुभं वन्यं नैवारम् आहारं कथं सीता उपभोक्ष्यते। सीता वादित्रनिर्घोषं श्रुत्वा शुभसमन्विता कथं क्रव्यादसिंहानां शब्दं श्रोष्यति अशोभनं। महेन्द्रध्वजसङ्काशः क्वानु शेते महाभुजः भुजं परिगसङ्काशम् उपादाय महाबलः। पद्मवर्णं सुकेशान्तं पद्मनिश्वासम् उत्तमं कदा द्रक्ष्यामि रामस्य वदनं पुष्करेक्षणं। वज्रसारमयं नूनं हृदयं मे न संशयः अपश्यन्त्या न तं यद्वै फलति इदं सहस्रदा। यत्त्वया करुणं कर्म व्यपोह्य मम बान्धवाः निरस्ताः परिधावन्ति सुकार्हाः कृपणावने। यदि पञ्चदशे वर्षे राघवः पुनरेष्यति जह्याद्राज्यं च कोशं च भरतः न उपलक्ष्यते। भोजयन्ति किल श्राद्धे केचित् स्वानेव बान्धवान् ततः पश्चात् समीक्षन्ते कृतकार्यादिजोत्तमान्। तत्र ये गुणवन्तश्च विद्वांसश्च द्विजादयः न पश्चात् ते अभिमन्यन्ते सुधाम् अपि सुरोपमाः। ब्राह्मणेषु अपि वृत्तेषु भुक्तशेषं द्विजोत्तमाः न अभ्युपेतुम् अलं प्राज्ञाः शृङ्गच्छेदम् इव ऋषभाः। एवं कनीयसा भ्रात्रा भुक्तं राज्यं विशाम्पते भ्राता ज्येष्ठः वरिष्ठश्च किमर्थं न अवमन्यते। न परेण आहृतं भक्ष्यं व्याघ्रः खादितुमिच्छति एवमेव नरव्याघ्रः परलीडं न मंस्यते। हविः आज्यं पुरोडाशः कुशाः यूपाश्च खादिराः न एतानि यातयामानि कुर्वन्ति पुनरध्वरे। तथा हि आत्तम् इदं राज्यं घृतसारं सुरामिव न अभिमन्तुम् अलं रामः नष्टसोमम् इव अध्वरम्। न एवं विधम् असत्कारं राघवः मर्शयिष्यति बलवानिव शार्दूलः वालदेहे अभिमर्शनम्। न एतस्य सहिता लोकाः भयं कुर्युः महामृदे अधर्मं तु इह धर्मात्मा लोकं धर्मेण योजयेत्। ननु असौ काञ्चनैः बाणैः महावीर्याः महाभुजः युगान्त इव भूतानि सागरान् अपि निर्दहेत्। स तादृशः सिंहबलः वृषभाक्षः नरर्षभः स्वयमेव हतः पित्रा जलजेन आत्मजः यथा। द्विजादिचरितः धर्मः शास्त्रे दृष्टः सनातनैः यदि ते धर्मनिरते त्वया पुत्रे निवासिते। गतिः एका पतिः नार्याः द्वितीया गतिः आत्मजः तृतीया ज्ञातयः राजन् चतुर्थीं नैव विद्यते। तत्र त्वं मम नैवासि रामश्च वनमाहितः न वनं गन्तुमिच्छामि सर्वथा हता त्वया। हतं त्वया राष्ट्रमिदं स राज्यं हताः स्म सर्वाः सहमन्त्रिभिश्च। हतासु पुत्रास्मि हताश्च पौराः सुतश्च भार्या च तव प्रहृष्टौ। इमां गिरं दारुणशब्दसंहितं निशम्य राम इति मुमोह दुःखितः। ततः स शोकं प्रविवेश पार्थिवः स्वदुष्कृतं चापि पुनस्तथा अस्मरत्। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे एकषष्टितमः सर्गः।
सीतारामाभ्यां नमः। द्विषष्टितमः सर्गः। एवं तु क्रुद्धया राजा राममात्रा सशोकया श्रावितः पुरुषः परुषं वाक्यं चिन्तयामास दुःखितः। चिन्तयित्वा स च नृपः मोहव्याकुलित इन्द्रियः अथ दीर्घेण कालेन संज्ञाम् आप परन्तपः। स संज्ञामुपलभ्य एव दीर्घमुष्णं च निःश्वसन् कौसल्यां पार्श्वतः दृष्ट्वा ततश्चिन्ताम् उपागमत्। तस्य चिन्तयमानस्य प्रत्यभात् कर्म दुष्कृतं यद् अनेन कृतं पूर्वम् अज्ञानात् शब्दवेदिना अमनाहातेन शोकेन रामशोकेन च प्रभुः। द्वाभ्यामपि महाराज शोकाभ्याम् अभितप्यते। दह्यमानस्तु शोकाभ्यां कौसल्याम् आह दुःखितः। वेपमानः अञ्जलिं कृत्वा प्रसादार्थम् अवाङ्मुखः। प्रसादये त्वां कौसल्ये रचितो अयं मया अञ्जलिः। वत्सला च अनृशंसा च त्वं हि नित्यं परेषु अपि। भर्ता च खलु नारीणां गुणवान् निर्गुणो अपि वा। धर्मं विमृशमानानां प्रत्यक्षं देवि दैवतं। सा त्वं धर्मपरा नित्यं दृष्टलोकपरावरा। न अर्हसे विप्रियं वक्तुं दुःखितापि सुदुःखितं। तद्वाक्यं करुणं याज्ञः श्रुत्वा दीनस्य भाषितं। कौसल्या व्यसृजत् बाष्पं प्रणाली इव नवोदकम्। सा मूर्ध्नि बद्ध्वा रुदती राज्ञः पद्ममिव अञ्जलिं। सम्भ्रमात् अब्रवीत्रस्ता त्वरमाण अक्षरं वचः। प्रसीद शिरसा याचे भूमौ निपतितास्मि ते। याचितास्मि हता देव क्षन्तव्या अहं न हि त्वया। न एषा हि सा स्त्री भवती श्लाघनीयेन धीमता। उभयोः लोकयोः लोके पत्याया सम्प्रसाद्यते। जानामि धर्मं धर्मज्ञ त्वां जाने सत्यवादिनं। पुत्रशोकार्तया तत्तो मया किमपि भाषितं। शोकः नाशयते धैर्यं शोकः नाशयते श्रुतं। शोकः नाशयते सर्वं नास्ति शोकसमो रिपुः। शक्यम् आपतितः सोढुं प्रहारः रिपुहस्ततः। सोढुम् आपतितः शोकः सुसूक्ष्मः अपि न शक्यते। वनवासाय रामस्य पञ्चरात्रो अत्र गण्यते। यः शोकहतहर्षायाः पञ्चवर्ष उपमो मम। तं हि चिन्तयमानायाः शोको अयं हृदि वर्धते। नदीनामिव वेगेन समुद्रसलिलं महत्। एवं हि कथयन्त्याः तु कौसल्यायाः शुभं वचः। मन्दरश्मिः अभूत् सूर्यः रजनी च अभ्यवर्तत। अतः प्रह्लादितः वाक्यैः देव्या कौसल्यया नृपः। शोकेन सम् आक्रान्तः निद्राया वशं येयिवान्। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे द्विषष्टितमः सर्गः। सीतारामाभ्यां नमः। शोक उपहतचेतनः अथ राजा दशरथः स चिन्ताम् अभ्यपद्यत। रामलक्ष्मणयोश्चैव विवासात् वासव उपमम् आपेदे उपसर्गः तं न तमः सूर्यमिव आसुरं। स भार्ये हि गते रामे कौसल्यां कौसलेश्वरः। विवक्षुः असितापाङ्गीं स्मृत्वा दुष्कृतमात्मनः। स राजा रजनीं षष्ठीं रामे प्रव्राजिते वनम्। अर्धरात्रे दशरथः सो अस्मरत् दुष्कृतं कृतं। स राजा पुत्रशोकार्तः स्मृत्वा दुष्कृतमात्मनः। कौसल्यां पुत्रशोकार्ताम् इदं वचनम् अब्रवीत्। यदा आचरति कल्याणी शुभं वा यदि वा अशुभं तदेव लभते भद्रे कर्ता कर्मजम् आत्मनः। गुरुलाघवम् अर्थानाम् आरम्भे कर्मणां फलं। दोषं वा यो न जानाति स बाल इति उच्यते। कश्चित् आम्रवणं चित्वा फल आशांश्च निषिञ्चति। पुष्पं दृष्ट्वा फले ग्रध्नुः स शोचति फल आगमे। अविज्ञाय फलं योगी कर्म
तु एव अनुधावति स शोचत् फलवेलायां यदा किं शुकसेचकः सो अहम् आम्रवणं चित्वा फलाशां च निषेचयम् रामं फल आगमे त्यक्त्वा पश्चात् शोचामि दुर्मतिः लब्धशब्देन त्यक्त्वा पश्चात् शोचामि दुर्मतिः लब्धशब्देन कौसल्ये कुमारेण धनुष्मता कुमारः शब्दवेदी इति मया पापमिदं कृतं तदिदं मे अनुसम्प्राप्तं देवी दुःखं स्वयं कृतं सम्मोहात् इह बालेन यथा स्यात् भक्षितं विषं यदा अन्यः पुरुषः कश्चित् पलाशैः मोहितः भवेत् एवं मयापि अविज्ञातं वेद्यम् इदं फलं देवी अनूढा त्वम् अभवः युवराजो भवामि अहं ततः प्रावृडनुप्राप्तां मम कामविवर्धिनी अपास्य हि रसान् भौमान् तप्त्वा च जगत् अंशुभिः परेत आचरितां भीमां रविः आचरते दिशम् उष्णम् अन्तर्ददे सद्यः स्निग्धा ददुशिरे गणाः ततो जगृशिरे सर्वे बेकसारङ्गबर्हिणः क्लिन्नपच्छ उत्तराः स्नाताः कृश्रादिव पतत्रिणः वृष्टिवात अवधूत अग्रान् पादपान् अभिपेदिरे पतितेन अम्बसा आचन्नः पतमानेन च असकृत् आबभौ मत्तसारङ्गतोयराशिः इव अचलः पाण्डुर अरुणवर्णानि स्रोतांसि विमलानि अपि शुश्रूः गिरिधातुभ्यः स भस्मानि भुजङ्गवत् तस्मिन् अतिसुखे काले धनुष्मान् इषुमान् रथि व्यायामकृतसङ्कल्पः सरयूम् अन्वगां नदीं निपाने महिषं रात्रौ गजं वा अभ्यागतं मृगम् अन्यद्वा श्वापदं किञ्चित् जिगांसुः अजितेन्द्रियः अथ अन्धकारे तु अश्रौषं जले कुम्भस्य पूर्यतः अचक्षुः विषये घोषं वारणमस्य इव नर्दतः ततो अहं शरमुद्धृत्य दीप्तम् आशीविशोपमं शब्दं प्रति गजप्रेप्सुः अभिलक्ष्यम् आपातयम् अमुञ्चं निशितं बाणम् अहम् आशीविशोपमं तत्र वाग् उषसि व्यक्ता प्रादुरासीत् वनौकसः हाहता इति पततः तोये बाणात् व्यथितबर्मणः तस्मिन् निपतिते भूमौ वागभूत् तत्र मानुषी कथम् अस्मद्विदेशस्त्रं निपतेत् च तपस्विनी प्रविविक्तां नदीं रात्रौ उदाहारः अहमागतः इषुणाभिगतः केन कस्य वापकृतं मया ऋषेः हि न्यस्तदण्डस्य वने वन्येन जीवितः कथं नु शस्त्रेण वधः मद्विदस्य विधीयते जटाभारधरस्य एव वल्कल अचिरवाससः को वदेन मम अर्ति स्यात् किं वा अस्य अपकृतं मया एवं निष्फलमारब्धं केवल अनर्थसंहितं न क्वचित् साधु मन्येत यतैव गुरुतल्पकं न इमं तथा अनुशोचामि जीवितक्षयम् आत्मनः मातरं पितरं च उभौ अनुशोचामि मद्वदे एतत् मिथुनं वृद्धं चिरकालभृतं मया मयि पञ्चत्वमापन्ने कां वृत्तिं वर्तयिष्यति वृद्धौ च मातापितरौ अहं च एक इषुना हतः केन स्म निगताः सर्वे सुबालेन अकृत आत्मना तां गिरं करुणं श्रुत्वा मम धर्मानुकाङ्क्षिणः कराभ्यां स शरं चापं व्यथितस्य अपतद्भुवि तस्य अहं करुणं श्रुत्वा ऋषेः विलपतो निशि सम्भ्रान्तः शोकवेगेन भृशम् आसं विचेतनः तं देशम् अहमागम्य दीनसत्त्वः मृदुः मनाः अपश्यम् इषुणातीरे सरयुवाः तापसं हतम् अवकीर्णजटावारं प्रविद्ध कलश उदकं
पां सुशोणितदिग्धाङ्गं शयानं शल्यवेदितं स माम् उद्वीक्ष्य नेत्राभ्यां त्रस्तम् अस्वस्थचेतनम् इति उवाच वचः क्रूरं दिदक्षन् इव तेजसा किं तवापकृतं राजन् वने निवसता मया जिगीषुः अम्बः गुर्वर्थं यद् अहं ताडितः त्वया एकेन खलु बाणेन मर्मणि अभिहते मयि दौ अन्धौ निहतौ वृद्धौ माता जनयित्वा च मे नूनं दुर्बलौ अन्धौ मत्प्रतीक्षौ पिपासितौ चिरम् आशां कृतां कष्टां तृष्णां सन्धारयिष्यतः न नूनं तपसः वा अस्ति फलयोगः श्रुतस्य वा पिता यन्मां न जानीते शयानं पतितं भुवि जानन्नपि च किं कुर्याद् अशक्तः च अपरिक्रमः विद्यमानम् इव अशक्तः त्रातुम् अन्यः नगः नगं पितुः त्वमेव मे गत्वा शीघ्रमाचक्ष्व राघव न त्वाम् अनुदहेत क्रुद्धः वनम् अग्निः इव येदितः इयम् एकपति राजन् यतो मे पितुराश्रमः तं प्रसादे गत्वा त्वं न त्वां संकुपितः शपेत् विशल्यां कुरु मां राजन् मर्म मे निशितः शरः रुणद्धि मृदु स उत्सेदं तीरम् अम्बुरयः यथा स शल्यः क्लिश्यते प्राणैः विशल्यः विनशिष्यति इति माम् अविशत् चिन्ता तस्य शल्य अपकर्षणे दुःखितस्य च दीनस्य मम शोकातुरस्य च लक्षयामास स ऋषिः चिन्तां मुनिसुतः तदा ताप्यमानं स मां कृश्रात् उवाच परम अर्थवित् सीदमानः विवृत्त अङ्गः चेष्टमानः गतक्षयं संस्तभ्य शोकं धैर्येण स्थिरचित्तः भवामि अहं ब्रह्महत्या कृतं तापं हृदयात् अपनीयता न द्विजातिः अहं राजन् मा भूते मनसः व्यथा शूद्रायाम् अस्मि वैश्येन जातः नरवराधिप इतीव वदतः कृश्रात् बाण अभिहतमर्मणः विगूर्णितः विचेष्टस्य वेपमानस्य भूतले तस्य तु आथाम्यमानस्य तं बाणम् अहम् उद्धरं स मामुदीक्ष्य सन्त्रस्तः जहौ प्राणान् तपोधनः जलार्द्रगात्रं तु विलप्य कृश्रं मर्मव्रणं सन्ततम् उच्छ्वसन्तं ततः सरैवां तमहं शयानं समीक्ष्य भद्रे सुभृशं विषण्णः इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 3षष्टितमः सर्गः सीतारामाभ्यां नमः 4षष्टितमः सर्गः वदम् अप्रतिरूपं तो महर्षेः तस्य राघवः विलपन्येव धर्मात्मा कौसल्यामिदमब्रवीत् तदज्ञानात् महत्पापं कृत्वा संकुलित इन्द्रियः एकस्तु अचिन्त्यं बुद्ध्या कथं नु सुकृतं भवेत् ततस्तं घटमादाय पूर्णं परमवारिणा आश्रमं तमहं प्राप्य यथा आख्यातपथं गतः तत्र अहं दुर्बलौ अन्धौ वृद्धौ अपरिणायकौ अपश्यं तस्य पितरौ लूनपक्षौ इव द्विजौ तन्निमित्त अभिरासीनौ कथाभिः अपरिश्रमौ तामाशां मत्कृते हीनौ उपासीनौ अनाथवत् शोक उपहतचित्तश्च भयसन्त्रस्तचेतनः तच्च आश्रमपदं गत्वा भूयः शोकमहं गतः पदशब्दं तो मे श्रुत्वा मुनिः वाक्यम् अभाषत किं चिरायसि मे पुत्र पानीयं क्षिप्रमाणय यन्निमित्तम् इदं तात सलिले क्रीडितं त्वया उत्कण्ठिता ते माता इयं प्रविश क्षिप्रमाश्रमं यद्वलीकं कृतं पुत्र मात्रा ते यदि वा मया न तन्मनसि कर्तव्यं त्वया तात तपस्विना त्वं गतिः तो अगतीनां च चक्षुः त्वं हीनचक्षुषां समासक् त्वयि प्राणाः कथं त्वं न अभिभाषसे मुनिम् अव्यक्तया वाचा तमहं सज्जमानया हीनव्यञ्जनया प्रेक्ष्य प्रियभीतचित्त इव अब्रुवम् मनसः कर्मचेष्टाभिः अभिसंस्थभ्य वाग्बलम् आचचक्षेतु अहं तस्मै पुत्रव्यजनजं भयम् क्षत्रियो अहं दशरथः न अहं पुत्रः महात्मनः सज्जन अवमतं
दुःखम् इदं प्राप्तं स्वकर्मजं भगवंश्चापहस्तो अहं सरयूतीरमागतः जिगांसुः श्वापदं किञ्चित् निपाने वा आगतं गजं ततः श्रुतः मया शब्दः जले कुम्भस्य पूर्यतः द्विपः अयम् इति मत्वा अहं बाणेन अभिहतः मया गत्वा तस्याः ततत्तीरं पश्यम् इषुणा हृदि विनिर्भिन्नं गतप्राणं शयानं भुवि तापसं ततः तस्यैव वचनात् उपेत्य परितप्यतः स मया सहसा बाण उद्धृतः मर्मतः तदा स च उद्धृतेन बाणेन सहसा स्वर्गम् स्थितः भगवन्तौ उभौ शोचन् अन्धौ इति विलप्य च अज्ञानात् भवतः पुत्र सहसा अभिहतः मया शेषम् एवं गते यत् स्यात् तत् प्रसीदतु मे मुनिः स तच्छ्रुत्वा वचक्रूरं मया तद् अगशंसिना न अशकत् तीव्रम् आयासं च स कर्तुं भगवान् ऋषिः स बाष्पपूर्णवदनः निःश्वसन् शोकमूर्छितः मामुवाच महातेजाः कृत अञ्जलिम् उपस्थितं यदि एतत् अशुभं कर्म न स्म मे कथये स्वयं फलेत् मूर्धा स्म ते राजन् सद्यः शतसहस्रदा क्षत्रियेण वदः राजन् वानप्रस्थे विशेषतः ज्ञानपूर्वं कृतः स्नानात् च्यावयेत् अपि वज्रिणात् सप्तधातु भवेत् मूर्धा मुनौ तपसि तिष्ठति ज्ञानात् विसृजतः शस्त्रं तादृशे ब्रह्मवादिनी अज्ञानात् हि कृतं यस्मात् इदं तेन जीवसे अपि हि अकुशलं न स्यात् राघवाणां कुतः भवान् नौ नृप तं देशम् इति मां च अभ्यभाषत अद्य तं द्रष्टुमिच्छावः पुत्रं पश्चिमदर्शनं रुधिरेण अवसिक्त अङ्गं प्रकीर्ण अजिनवाससं शयानं भुवि निस्सज्ञं धर्मराजवशं गतम् अत अहम् एकस्तं देशं नीत्वा तौ वृषदुःखितौ अस्पर्शयम् अहं पुत्रं तं मुनिं सह भार्यया तौ पुत्रमात्मनः स्पृष्ट्वा तम् आसाद्य तपस्विनौ निपेततुः शरीरे अस्य पिता च एनम् उवाचः न अभिवादयसे माम् अद्य न च माम् अभिभाषसे किं च शेषे तु भूमौ त्वं वत्स किं कुपितो हि असि ननु अहं ते अप्रियः पुत्र मातरं पश्य धार्मिकीं किं च न आलिङ्गसे पुत्र सुकुमारवचो वद कस्य वा पररात्रे अहं शोष्यामि हृदयङ्गमम् अधीयानस्य मधुरं शास्त्रं वा अन्यद्विशेषतः को मां सन्ध्याम् उपास्यैव स्नात्वा हुतहुताशनः श्लाघयिष्यति उपासीनः पुत्रशोकभयार्दितं कन्दमूलफलं कृत्वा यो मां प्रियम् इव अतिथिं भोजयिष्यति अकर्मण्यम् अप्रग्रहम् अनायकम् इमाम् अन्धां च वृद्धां च मातरं ते तपस्विनीं कथं पुत्र भरिष्यामि कृपणं पुत्रगर्दिनीं तिष्ठ मामागमः पुत्र यमस्य सदनं प्रति श्वः मया सह गन्तासि जनन्या च समेदितः उभौ अपि च शोकार्थौ अनाथौ कृपणौ वने क्षिप्रमेव गमिष्यावक त्वया हीनौ यमक्षयं ततो वैवस्वतं दृष्ट्वा तं प्रवक्ष्यामि भारतीं क्षमतां धर्मराजः मे बिभ्रियात् पितरौ अयं दातुम् अर्हति धर्मात्मा लोकपालः महायशाः ईदृशस्य मम अक्षय्याम् एकाम् अभयदक्षिणाम् अपापो असि यथा पुत्र निहतः पापकर्मणा तेन सत्येन गच्छ आशु ये लोकाः तु अस्त्रयोधिनां यां हि शूरा गतिं यान्ति सङ्ग्रामेषु अनिवर्तिनः हतास्तु अभिमुखाः पुत्र गतिं तां परमां व्रज यां गतिं सगरः शैब्यः दिलीपः जनमेजयः नहुषः दुन्दुमारश्च प्राप्ताः तां गच्छ पुत्रः या गतिः सर्वभूतानां स्वाध्यायात् तपसश्च या भूमिदस्य आहित अग्नेश्च एकपत्नी व्रतस्य च गोसहस्रपदातॄणां गुरुसेवा भृतामपि
देहन्यासकृतां या च तां गतिं गच्छ पुत्रक न हि तु अस्मिन् कुले जातः गच्छति अकुशलं गतिं स तु यास्यति येन त्वं निगतः मम बान्धवः एवं स कृपणं तत्र पर्यदेव यथा असकृत् ततो अस्मै कर्तुम् उदकं प्रवृत्तः सह भार्यया स तु दिव्येन रूपेण मुनिपुत्रः स्वकर्मभिः स्वर्गम् अद्यारुहच्छिप्रं शक्रेण सह धर्मवित् आबभाषे च तौ वृद्धौ शक्रेण सह तापसः आश्वस्य च मुहूर्तं तु पितरं वाक्यम् अब्रवीत् स्थानम् अस्मि महत् प्राप्तः भवतः परिचारणात् भवन्तौ अपि च क्षिप्रं मम मूलम् उपैष्यतः एवमुक्त्वा तु दिव्येन विमानेन वपुष्पता आरुरोह दिवं क्षिप्रं मुनिपुत्रः जितेन्द्रियः स कृत्वा उदकं तूर्णं तापसः सह भार्यया मामुवाच महातेजाः कृत अञ्जलिम् उपस्थितम् अद्य एव जहीमां राजन्मरणेन अस्मि मेवथा यः शरण एकपुत्रं मां त्वम् अकार्षीः अपुत्रकं त्वया अपि च यदज्ञानात् हतः मे स बालकः तेन त्वामपि शप्स्ये अहं सुदुःखम् अतिदारुणं पुत्रव्यजनजं दुःखं यद् एतत् मम साम्प्रतम् एवं त्वं पुत्रशोकेन राजन् कालं करिष्यसि अज्ञानातो हतः यस्मात् क्षत्रियेण त्वया मुनिः तस्मात् त्वां न आविशति आशु ब्रह्महत्या नराधिप त्वामपि एतादृशः भावः क्षिप्रमेव गमिष्यति जीवित अन्तकरः घोरः दातारम् इव दक्षिणाम् एवं शापं मयि न्यस्त विलप्य करुणं बहु चिताम् आरोप्य देहं तन्मिथुनं स्वर्गम् अभ्ययात् तद् एतत् चिन्तयानेन स्मृतं पापं मया स्वयं तदा बाल्यात् कृतं देवी शब्दवेदी अनुकर्षिणा तस्य अयं कर्मणः देवी विपाकः उपस्थितः अपथ्यैः सह सम्भुक्ते व्याधिः अन्नरसे यथा तस्मात् माम् आगतं भद्रे तस्य उदारस्य तद्वचः इत्युक्त्वा स रुदंस्तत्रस्थः भार्यामाह तु भूमिपः यदहं पुत्रशोकेन संत्यजिष्यामि जीवितं चक्षुर्भ्यां त्वां न पश्यामि कौसल्ये त्वं हि मां स्पृश यमक्षयम् अनुप्राप्ताः द्रक्ष्यन्ति न हि मानवाः यदि मां संस्पृशेद् रामः सकृद् अन्वारबेतवा धनं वा यौवराज्यं वा जीवेयम् इति मे मतिः न तन्मे सदृशं देवी यन्मया राघवे कृतं सदृशं तत्तु तस्य एव यद् अनेन कृतं मयि दुर्वृत्तमपि कः पुत्रं त्यजेत् भुवि विचक्षणः कश्च प्रव्राज्यमानः वा न असूयेत पितरं सुतः चक्षुषा त्वां न पश्यामि स्मृतिर्मम विलुप्यते दूताद् वैवस्वतस्य एते कौसल्ये त्वरयन्ति माम् अतः तु किं दुःखतरं यदहं जीवितक्षये न हि पश्यामि धर्मज्ञं रामं सत्यपराक्रमं तस्य अदर्शनजः शोकः सुतस्य अप्रतिकर्मणः उच्छोषयति वै प्राणान् वारी स्तोकम् इव आतपः न ते मनुष्याः देवाः ते ये चारुशुभकुण्डलं मुखं द्रक्ष्यन्ति रामस्य वर्षे 15 पुनः पद्मभद्रे क्षणं सुदंष्ट्रं चारुणासिकं धन्या द्रक्ष्यन्ति रामस्य तारादिवसमं मुखं सदृशं शरदस्य इन्दोः फुल्लस्य कमलस्य च सुगन्धि मम रामस्य धन्या द्रक्ष्यन्ति ये सुखं निवृत्तवनवासं तम् अयोध्यां पुनरागतं द्रक्ष्यन्ति सुखिनः रामं शुक्रं मार्गगतं यथा कौसल्ये चित्तमोहेन हृदयं सीदत इतराम् कौसल्ये चित्तमोहेन हृदयं सीदतेतरां वेदयेन च संयुक्तान् शब्दस्पर्शरसान् अहं चित्तनाशात् विपद्यन्ते सर्वाणि एव इन्द्रियाणि हि क्षीणस्नेहस्य दीपस्य संसक्ता
रश्मयः यथा अयम् आत्मभवः शोकः माम् अनाथम् अचेतनं संसादयति वेगेन यथा कूलं नदीरयः हा राघव महाबाहो हा मम आयासनाशन हा पितृप्रिय मे नाथ हा मम असि गतः सुतः हा का कौसल्ये न पश्यामि हा सुमित्रे तपस्विनी हा नृशंसे मम अमित्रे कैकेयी कुलपांसिनी इति मातुश्च रामस्य सुमित्रायाश्च सन्निधौ राजा दशरथः शोचन् जीवितान्तम् उपागमत् तदा तु दीनः कथयन्नराधिपः प्रियस्य पुत्रस्य विवासन आतुरः गते अर्धरात्रे वृषदुःखपीडितः तदा जहौ प्राणम् उदारदर्शनः इत्यादि श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 64तमः सर्गः। सीतारामाभ्यां नमः। 65तमः सर्गः। अथ रात्र्यां व्यतीतायां प्रातरेव अपरे अहनि वन्दिनः पर्युपातिष्ठन् तत् पार्थिव निवेशनं सूताः परमसंस्काराः मागधाश्च उत्तमश्रुताः गायकाः श्रुतिशीलाश्च निगदन्तः पृथक् पृथक् राजानं स्तुवतां तेषाम् उदात्त अभिहित आशिषा प्रासादभोगविस्तीर्णः स्तुतिशब्दः हि अवर्तत ततस्तु स्तुवतां तेषां सूतानां पाणिवादकाः अपदानानि उदाहृत्य पाणिवादानि अवादयन् तेन शब्देन विहगाः प्रतिबुद्धाश्च सस्वनुः शाकाः तथा शाकास्ताः पञ्चरस्ताश्च ये राजकुलगोचराः व्याहृताः पुण्यशब्दाश्च वीणानां चापि निस्वनाः आशीः गेयं च गाथानां पूरयामास वेश्म ततः शुचिसमाचाराः पर्युपस्थानकोविदाः श्रीवत्सवरभूयिष्ठाः उपतस्तुः यथा पुरा हरिचन्दनसम्पृक्तम् उदकं काञ्चनैर्घटैः आनिन्युः स्नानशिक्षान्याः यथा कालं यथा विधि मंगल आलम्बनीयानि प्राशनीयानि उपस्करान् उपानिन्युः तथा पुण्याः कुमारी बहुलाः स्त्रियः सर्वलक्षणसम्पन्नं सर्वविधिवत् अर्चितं सर्वं सुगुणलक्ष्मीवत् तदभूत अभिहारिकं ततः सूर्योदयं यावत् सर्वं परिसम् उत्सुकं तस्थौ अनुपसम्प्राप्तं किंस्वित् इति उपशङ्कितम् अतयाः कौसलेन्द्रस्य शयनं प्रत्यनन्तराः ताः स्त्रियस्तु समागम्य भर्तारं प्रत्यबोधयन् अथापि उचितवृत्ताः ताः विनयेन नयेन च न हि अस्य शयनं पृष्ट्वा किञ्चिदपि उपलेभिरे ताः स्त्रियः स्वप्नशीलज्ञाः चेष्टां सञ्चलनादिषु तावेपतु परीताश्च राज्ञः प्राणेषु शङ्किताः प्रतिस्रोतः तृण अग्राणां सदृशं सञ्चकाशिरे अतः सन्देहमानानां स्त्रीणां दृष्ट्वा च पार्थिवं यत्तदा अशङ्कितं पापं तदा जज्ञे विनिश्चयः कौसल्या च सुमित्रा च पुत्रशोकपराजिते प्रसुप्ते न बुध्येते यथा कालसमन्विते निष्प्रभासा विवर्णा च सन्ना शोकेन सन्नता न व्यराजत कौसल्या तारा इव तिमिर आवृता कौसल्या अनन्तरव्राक्यः सुमित्रा तदनन्तरं न स्म विभ्राजते देवी शोक अश्रु लुलित आननाः ते च दृष्ट्वा तथा सुप्ते उभे देव्यौ च तं नृपं सुप्तमेव उद्गतप्राणम् अन्तःपुरम् अमन्यथ ततः प्रचुक्रुषुः दीनाः सस्वरं तावराङ्गनाः करेणेव इव अरण्ये स्थानप्रच्युतयूतपाः तासामाक्रन्दशब्देन सहसा उद्गतवेतने चेतने कौसल्या च सुमित्रा च त्यक्तनिद्रे बभूवतुः कौसल्या च सुमित्रा च दृष्ट्वा स्पृष्ट्वा च पार्थिवं हानाथ इति परिकृष्य पेततुः धरणीतले सा कौसलेन्द्रदुहिता चेष्टमाना महीतले स न भ्राजते रजोद्वस्ता तारा इव गगनच्युता नृपे शान्तगुणे जाते कौसल्यां
पतिताम्बुवे अपश्यन्स्ताः स्त्रियः सर्वाः हतां नागवधूमिव। ततः सर्वा नरेन्द्रस्य कैकेयी प्रमुखाः स्त्रियः रुदन्त्यः शोकसन्तप्ताः निपेतुः गतचेतनाः। ताभिः स बलवान्नादः क्रोशन्तीभिः अनुद्रुतः येन स्वीतीकृतः भूयः तद्गृहं अनादयत्। ततः परित्रस्तसम्भ्रान्त पर्युत्सुकजनाकुलं सर्वतः तुमुलाक्रान्तं परिताप आर्तबान्धवं सद्यः निपतित आनन्दं दीनं विक्लवदर्शनं बभूव नरदेवस्य सद्य दिष्टान्तमीयुषुः। अतीतमाज्ञायतो पार्थिवर्षभं यशस्विनं तं परिवार्य पत्न्यः भृशं रुदन्त्यः करुणं सुदुःखिताः प्रगृह्य बाहो व्यलपन् अनाथवत्। इतिहासे श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे पञ्चषष्टितमः सर्गः। सीतारामाभ्यां नमः। षट्षष्टितमः सर्गः। तम् अग्निमिव संशान्तम् अम्बुहीनम् इव अर्णवं गतप्रभमिव आदित्यं स्वर्गस्थं प्रेक्ष्य भूमिपं कौसल्या बाष्पूर्णाक्षी विविधं शोककर्षिता उपगृह्य शिरः राज्ञः कैकेयीं प्रत्यभाषत। सखामा भव कैकेयी भुङ्क्षराज्यमकण्टकं त्यक्त्वा राजानमेकाग्रान् नृशंसे दुष्टचारिणी विहाय मां गतः रामः भर्तां च स्वर्गतः मम विपते स अर्थहीना इव न अहं जीवितुमुत्सहे। भर्तारं तु परित्यज्य का स्त्री दैवतमात्मनः इच्छे जीवितुम् अन्यत्र कैकेय्याः त्यक्तधर्मणः न लुब्धः बुध्यते दोषान् किं पाकमिव भक्षयन्। कुब्जानिमित्तं कैकेय्या राघवाणां कुलं हतम् अनियोगे नियुक्तेन राज्ञा रामं विवासितं सभार्यं जनकः श्रुत्वा परितप्स्यति अहं यथा स मामनाथां विधवां न अद्य जानाति धार्मिकः रामः कमलपत्राक्षः जीवन् आशाम् इतः गतः। विदेहराजस्य सुता तथा चारु तपस्विनी दुःखस्य अनुचिता दुःखं वने परिउद्विजिष्यति। नदतां भीमघोषाणां निशासु मृगपक्षिणां निशम्यमाना सन्त्रस्ता राघवं संश्रयिष्यति। वृद्धश्चैव अल्पपुत्रश्च वैदेहीम् अनुचिन्तयन् स अपि शोकसमाविष्टः नूनं त्यक्षति जीवितं। साहं ये अद्यैव दृष्टान्तं गमिष्यामि पतिव्रता इदं शरीरम् आलिङ्ग्य प्रवेक्ष्यामि हुताशनं। तां ततः सम्परिष्वज्य विलपन्तीं तपस्विनी व्यपनिन्युः सुदुःखार्तां कौसल्यां व्यावहारिकाः तैलद्रोण्यां तदा अमात्याः संवेश्य जगतीपतिं राज्ञः सर्वाणि यथादिष्टाः चुक्रुः कर्माणि अनन्तरम् न तु संकालनं राज्ञः विना पुत्रेण मन्त्रिणः सर्वज्ञाः कर्तुमीशुः ते ततो रक्षन्ति भूमिपं तैलद्रोण्यां शायितं तं सचिवैः तु नराधिपं हा मृतः अयम् इति ज्ञात्वा स्त्रियः ताः पर्यदेवयन् बाहून् उत्सृत्य कृपणाः नेत्रप्रस्रवणैः मुखैः रुदन्त्यः शोकसन्तप्ताः कृपणं पर्यदेवयन् हा महाराज रामेण सततं प्रियवादिना विहीनाः सत्यसन्देन किमर्थं विजहासिनः कैकेय्या दुष्टभावाया राघवेण विवर्जिताः कथं सपत्न्या वत्स्यामः समीपे विधवा वयं सहीनातः च स अस्माकं तव च प्रभुः आत्मवान् वनं रामः गतः श्रीमान् विहाय नृपतिश्रियं त्वया तेन च वीरेण विना व्यसनमोहिताः कथं वयं निवत्स्यामः कैकेय्या च विदूषिताः यया च राजा रामश्च लक्ष्मणश्च महाबलः सीतया सह संत्यक्ताः सा कम् अन्यं न हास्यति ता
बाष्पेन स संवीताः शोकेन विपुलेन च विचष्टन्त निरानन्दाः राघवस्य वरस्त्रियः निशानक्षत्रहीना इव स्त्रीव भर्तु विवर्जिता पुरी न अराजत अयोध्याहीना राज्ञा महात्मना बाष्पर्याकुलजनाः हाहाभूतकुलाङ्गना चत्वरवेश्मान्ताः न बभ्राजयता पुरं गते तु शोकात्रिदिवं नराधिपे महीतलस्तासु नृपाङ्गनासु च निवृत्तचारः सहसागतो रविः प्रवृत्तचारा रजनीः उपस्थिता ऋते तु पुत्राद् दहनं महीपतेः न अरोचयन्तं ते सुहृदः समागताः इतीव तस्मिन् शयने निवेशयन् विचिन्त्य राजानम् अचिन्त्य दर्शनं गतप्रभादौ द्यौरिव भास्करं विना व्यपेतनक्षत्रगणेव शर्वरी पुरी बभासे रहिता महात्मना कण्ठाकुलमार्गचत्वरा नराश्च नार्यश्च समेत्य सङ्गशः विगर्हमाणाः भरतस्य मातरं तदा नगर्यां नरदेव संक्षये बभूः आर्ताः न च शर्मलेभिरे इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे षट्षष्टितमः सर्गः सीतारामाभ्यां नमः सप्तषष्टितमः सर्गः आक्रन्दिता निरानन्दा स अस्त्रकण्ठजनाविला अयोध्यायाम् अवतता सा व्यतीयाय शर्वरी व्यतीतायां तु शर्वर्याम् आदित्यस्य उदये ततः समेत्य राजकर्तारः सभाम् ईयुः द्विजातयः मार्कण्डेयः मौद्गल्यः वामदेवश्च कश्यपः कात्यायनः गौतमश्च जाबालिश्च महायशाः एते द्विजाः सह अमात्यैः पृथग् वाचम् उदीरयन् वसिष्ठमेव अभिमुखाः श्रेष्ठं राजपुरोहितम् अतीता शर्वरी दुःखं यानः वर्षशतोपमा अस्मिन् पञ्चत्वमात्मा आपन्ने पुत्रशोकेन पार्थिवे स्वर्गस्थश्च महाराजः रामश्च अरण्यमाश्रितः लक्ष्मणश्चापि तेजस्वी रामेण एव गतः सः उभौ भरतशत्रुघ्नौ केकयेषु परन्तपौ पुरे राजगृहे रम्ये मातामहनिवेशने इक्ष्वाकूणाम् इह अद्यैव कश्चित् राजा विधीयताम् अराजकं हि नः राष्ट्रं विनाशं अवाप्नुयात् न अराजके जनपदे विद्युन्माली महास्वनः अभिवर्षति पर्जन्यः महीं दिव्येन वारिणा न अराजके जनपदे बीजमुष्टिः प्रकीर्यते न अराजके पितुः पुत्रः भार्या वा वर्तते वशे अराजके धनं नास्ति भार्या अपि अराजके इदम् अत्याहितं च अन्यत् कुतः सत्यम् अराजके न अराजके जनपदे कारयन्ति सभां नराः उद्यानानि च रम्याणि हृष्टाः पुण्यग्रहाणि च न अराजके जनपदे यज्ञशीलाः द्विजातयः सत्राणि अन्वासते दान्ताः ब्राह्मणः संश्रितव्रताः न अराजके जनपदे महायज्ञेषु यज्वनः ब्राह्मणाः वसुसम्पूर्णाः विसृजन्ति आप्तदक्षिणाः न अराजके जनपदे प्रहृष्टनटनर्तकाः उत्सवाश्च समाजाश्च वर्धन्ते राष्ट्रवर्धनाः न अराजके जनपदे सिद्धार्थाः व्यवहारिणः कथाभिः अभिरज्यन्ते कथाशीलाः कथाप्रियैः न अराजके जनपदे तु उद्यानानि समागताः सायाह्ने क्रीडितुं यान्ति कुमार्यः हेमभूषिताः न अराजके जनपदे धनवन्तः सुरक्षिताः शेरते विवृतद्वाराः कृषिगोरक्षजीविनः न अराजके जनपदे वाहनैः शीघ्रवाहिभिः नरा निर्यान्ति अरण्यानि नारीभिः सह कामिनः न अराजके जनपदे वृद्धघण्टा विषानिनः अटन्ति राजमार्गेषु कुञ्जराः षष्टिहायनाः न अराजके जनपदे शरान् सन्ततं
अस्यताम् श्रूयते तलनिर्घोष इषु अस्त्राणाम् उपासने न अराजके जनपदे वणिजः दूरगामिनः गच्छन्ति क्षेममध्वानं बहुपण्य समाचिताः न अराजके जनपदे चरेति एकचरः वशी भावयन् आत्मना आत्मानं यत्र सायं गृहो मुनिः न अराजके जनपदे योगक्षेमः प्रवर्तते न चापि अराजके सेना शत्रून् विषहते युधि न अराजके जनपदे हृष्टैः परमवाजिभिः नराः संयान्ति सहसा रथैश्च प्रतिमण्डिताः न अराजके जनपदे नराः शास्त्रविशारदाः संवदन्तः उपतिष्ठन्ते वनेषु उपवनेषु च वा न अराजके जनपदे माल्यमोदकदक्षिणाः देवता अभ्यर्चन अर्थाय कल्प्यन्ते नियतैः जनैः न अराजके जनपदे चन्दन अगरुरूषिताः राजपुत्रा विराजन्ते वसन्ते इव शाकिनः यथा हि अनुदका नद्यः यथा वापि अतृणं वनम् अगोपाला यथा गावः तथा राष्ट्रम् अराजकं ध्वजः रथस्य प्रज्ञानं धूमः ज्ञानं विभावसोः तेषां योनः ध्वजः राजा सः देवत्वं यतो गतः न अराजके जनपदे स्वकं भवति कस्यचित् मत्स्या इव जनाः नित्यं भक्षयन्ति परस्परं ये हि संभिन्नमर्यादाः नास्तिकाश्चिन्न संशयाः ते अपि भावाय कल्पन्ते राजदण्डनिपीडिताः यथा दृष्टिः शरीरस्य नित्यमेव प्रवर्तते तथा नरेन्द्रः राष्ट्रस्य प्रभवः सत्यधर्मयोः राजा सत्यं च धर्मश्च राजा कुलवतां कुलं राजा माता पिता चैव राजा हितकरः नृणां यमः वैश्रवणः यशक्रः वरुणश्च महाबलः विशिष्यन्ते नरेन्द्रेण वृत्तेन महता ततः अहो तम इव इदं स्यात् नः प्रज्ञायेथ किञ्चन राजा चेत् न भवेत् लोके विभजन् साधु असाधुनि जीवति अपि महाराजे तवैव वचनं वयम् न अतिक्रामामहे सर्वे वेलां प्राप्य इव सागरः स नः समीक्ष्य द्विजवर्यवर्वृत्तं नृपं विना राष्ट्रमरण्यभूतं कुमारमिश्वाकुसुतं तथा अन्यं त्वमेव राजानम् इह अभिषेचय इति श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 67तमः सर्गः। सीतारामाभ्यां नमः। 68तमः सर्गः। तेषां तद्वचनं श्रुत्वा वसिष्ठः प्रत्युवाचः मित्र अमात्यजनान् सर्वान् ब्राह्मणान् तदा तान् इदं वचः यद् असौ मातुलकुले तद्दत्तराज्यः परं सुखी भरतः वसति भ्रात्रा शत्रुघ्नेन मुदान्वितः तत्शीघ्रं जवनादूताः गच्छन्तु त्वरितं हयैः आनेतुं भ्रातरौ वीरौ किं समीक्षामहे वयं गच्छन्तु इति ततः सर्वे वसिष्ठं वाक्यम् अब्रुवन् तेषां तद्वचनं श्रुत्वा वसिष्ठः वाक्यम् अब्रवीत् ये हि सिद्धार्थविजय जयन्त अशोकनन्दन श्रूयताम् इति कर्तव्यं सर्वानेव ब्रवीमि वः। पुरं राजगृहं गत्वा शीघ्रजवैः हयैः त्यक्तशोकैः इदं वाच्यः शासनात् भरतो मम पुरोहितः त्वां कुशलं प्राह सर्वे च मन्त्रिणः त्वरमाणश्च निर्याहि कृत्यम् अत्यैकं त्वया मा च अस्मै प्रोषितं रामं मा च अस्मै पितरं मृतं भवन्तः संशिशुः गत्वा राघवाणाम् इतः क्षयं कौशेयानि च वस्त्राणि भूषणानि वराणि च क्षिप्रमादाय राज्ञश्च भरतस्य च गच्छत दत्तपत्यशना दूता जग्मुः स्वं निवेशनं कैकेयांस्ते गमिष्यन्तः हयानारुह्य सम्मतान् ततः प्रास्तानिकं कृत्वा कार्यशेषम् अनन्तरं वसिष्ठेन अभ्यनुज्ञाताः दूता सत्सन्त्वरितं ययुः न्यन्तेन अपरतालस्य
प्रलम्बस्य उत्तरं प्रति निषेवमाणाः ते जग्मुः नदी मध्येन मालिनीं ते हस्तिनापुरे गङ्गां तीर्त्वा प्रत्यङ्मुखाययुः पाञ्चालदेशमासाद्य मध्येने कुरु जाङ्गलं सरांसि च सुफुल्लानि नदीश्च विमलोदकाः निरीक्षमाणाः जग्मुः ते दूताः कार्यवशाद्धृतं ते प्रसन्न उदकां दिव्यां नानाविकगसेविताम् अतिजग्मुः वेगेन शरदण्डां जलाकुलां निकुलवृक्षम् आसाद्य दिव्यं सत्योपयाचनम् अभिगम्य अभिवाद्यं तं कुलिङ्गं प्राविशन् पुरीम् अभिकालं ततः प्राप्य तेजो अभिवनात् च्युताः पितृपैतामहीं पुण्यां तेरुः इक्षुमतीं नदीम् अवेक्ष्य अञ्जलिपानांश्च ब्राह्मणान् वेदपारगान् ययुः मध्येन बाह्लीकान् सुदामानं च पर्वतं विष्णोः पदं प्रेक्ष्यमाणाः विपाशां चापि शाल्मलीं नदीः वापि तटाकानि पल्वलानि सरांसि च पश्यन्तः विविधांश्चापि सिंहान् व्याघ्रान् मृगान् द्विपान् ययुः पताति महता शासनं भर्तुरीप्सवः ते शान्तवाहना दूता विकृष्टेन सथापथा गिरिव्रजं पुरवरं शीघ्रम् आसेदुः अञ्जसा भर्तुः प्रियार्थं कुलरक्षणार्थं भर्तुश्च वंशस्य परिग्रहार्थम् अहेडमानाः त्वरया स्म दूताः रात्र्यान्तु ते तत्पुरमेव याताः। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे अष्टषष्टितमः सर्गः। श्री सीतारामाभ्यां नमः। 69तमः सर्गः। यामेव रात्रिं ते दूताः प्रविशन्ति स्म तां पुरीं भरतेन अपि तां रात्रिं स्वप्नः दृष्टः अयम् अप्रियः व्युष्टामेव तु तां रात्रिं दृष्ट्वा तं स्वप्नम् अप्रियं पुत्रः राजाधिराजस्य सुभृशं पर्यतप्यत तप्यमानं तमाज्ञाय वयस्याः प्रियवादिनः आयासं विनयिष्यन्तः सभायां चक्रिरे कथाः बाधयन्ति तदा शान्तिं लासयन्ति अपि च अपरे नाटकानि अपरे सम् आहुः हास्यानि विविधानि च स तैः महात्मा भरतः सखिभिः प्रियवादिभिः गोष्ठीहास्यानि कुर्वद्भिः न प्राकृष्यत राघवः तम् अब्रवीत् प्रियसखः भरतं सखिभिः वृथं सुहृद्भिः पर्युपासीनः किं सखेन अनुमोदसे एवं ब्रुवाणं सुहृदं भरतः प्रत्युवाचः शृणु त्वं यन्निमित्तं मे दैन्यम् एतत् उपागतं स्वप्ने पितरम् अद्राक्षं मलिनं मुक्तमूर्धजं पतन्तम् अद्रिशिखरात् कलुषे गोमये हृदे प्लवमानश्च मे दृष्टः स तस्मिन् गोमये हृदे पिबन् अञ्जलिना तैलं हसन्निव मुहुर्मुहुः ततः तिलोधनं भुक्त्वा पुनः अदशिराः तैलेन अभ्यक्त सर्वाङ्गः तैलमेव अन्वगाहत स्वप्ने अभिसागरं शुष्कं चन्द्रं च पतितं भुवि उपरुद्धां च जगतीं तमसा इव समावृताम् औपवाह्यस्य नागस्य विषाणं शकलीकृतं सहसा चापि संशान्ताः ज्वलिता जातवेदसः अवधीर्णां च पृथिवीं शुष्कांश्च विविधान् द्रुमान् अहं पश्यामि विध्वस्तान् स धूमांश्चैव पर्वतान् पीठे काष्ण्यायसे चैव निषण्णं कृष्णवाससं प्रहरन्ति स्म राजानं प्रमदाः कृष्णपिङ्गलाः करमाणश्च धर्मात्मा रक्तमाल्यानुलेपनः रथेन करयुक्तेन प्रयातः दक्षिणामुखः प्रहसन्तीव राजानं प्रमदा रक्तवासिनी प्रकर्षन्ति मया दृष्टा राक्षसी विकृता नरा एवमेतत् मया दृष्टिम् इमं रात्रिं भयावहाम् अहं रामः अथवा राजा लक्ष्मणः वा मरिष्यति नरः यानेन यः स्वप्ने
करयुक्तेन यातिः अचिरात् तस्य धूम्राग्रं चितायां सम्प्रदृश्यते। एतत् निमित्तं दीनः अहं न वचः प्रतिपूजये। शुष्यन्तीव च मे कण्ठः न स्वस्थम् इव मे मनः। न पश्यामि भयस्थानं भयं चैव उपधारये। भ्रष्टश्च स्वरयोगः मे छाया च अपगता मम। जुगुप्सु इव च आत्मानं न च पश्यामि कारणम्। इमां च दुःस्वप्नगतिं निशम्य हि तु अनेकरूपाम् अवितर्कितां पुरा। भयं महत्तद्हृदयात् न याति मे विचिन्त्य राजानम् अचिन्त्य दर्शनम्। इति श्रीमद् रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 59तमः सर्गः। सीतारामाभ्यां नमः। 70तमः सर्गः। भरते ब्रुवति स्वप्नं दूताः ते क्लान्तवाहनाः प्रविश्य असह्यपरिकं रम्यं राजगृहं पुरं। समागम्य च राज्ञा ते राजपुत्रेण च अर्चिताः। राज्ञः पादौ गृहीत्वा च तम् ऊचुः भरतं वचः। पुरोहितः त्वां कुशलं प्राह सर्वे च मन्त्रिणः। तरमाणश्च निर्याहि कृत्यम् आत्ययिकं त्वया। इमानि च महार्घाणि वस्त्राणि आभरणानि च प्रतिगृह्य विशालाक्ष मातुलस्य च दापय। अत्र 20 कोट्यः तु नृपतेः मातुलस्य ते 10 कोट्यः तु सम्पूर्णाः तथैव च नृपात्मज। प्रतिगृह्य तु तत्सर्वं स्वनुरक्तः सुहृज्जने। दूतानुवाच भरतः कामैः प्रतिपूज्यतान्। कच्चित् स कुशली राजा पिता दशरथो मम। कच्चित् आरोग्यतां रामे लक्ष्मणे च महात्मनि। आर्या च धर्मनिरता धर्मज्ञा धर्मवादिनी। अरोगा चापि कौसल्या माता रामस्य धीमतः। कच्चित् सुमित्रा धर्मज्ञा जननी लक्ष्मणस्य या। शत्रुघ्नस्य च वीरस्य अरोगा चापि मध्यमा। आत्मकामा सदा चण्डी क्रोधना प्राज्ञमानिनी। अरोगा चापि मे माता कैकेयी किमुवाचः। एवमुक्तास्तु ते दूताः भरतेन महात्मना। ऊचुः सम्प्रश्रितं वाक्यम् इदं त भरतं तदा। कुशलाः ते नरव्याघ्र येषां कुशलमिच्छसि। श्रीश्च त्वां वृणुते पद्मा युज्यतां चापि ते रतः। भरतश्चापि तान् दूतान् एव मुक्तः अभ्यभाषत। अपृच्छे अहं महाराजं दूताः संत्वरयन्ति माम्। एवमुक्त्वा तु तान् दूतान् भरतः पार्थिवात्मजः दूतैः संजोतितः वाक्यं मातामहम् उवाचः। राजन् पितुः गमिष्यामि सकाशं दूतचोदितः। पुनरपि अहमे येष्यामि यदा मे त्वं स्मरिष्यसि। भरतेन एव मुक्तस्थो नृपः मातामहः तदा तमुवाच शुभं वाक्यं शिरसि आग्राय राघवं। गच्छ तात अनुजाने त्वां कैकेयी सुप्रजाः त्वया। मातरं कुशलं ब्रूयाः पितरं च परन्तप। पुरोहितं च कुशलं ये च अन्ये द्विजसत्तमाः। तौ च तात महेश्वासौ भ्रातरौ रामलक्ष्मणौ। तस्मै हस्ति उत्तमां चित्रान् कम्बलान् अजिनानि च सत्कृत्य कैकेयः राजा भरताय ददौ धनम्। अन्तःपुरे अतिसमृद्धान् व्याघ्रवीर्यबलोपमान् दंष्ट्रायुक्तान् महाकायान् शुनश्च उपायनं ददौ। रुक्मनिष्कसहस्रे 16 अश्वशतानि च सत्कृत्य कैकेयी पुत्रं केकयः धनमादिशत्। तदा अमात्यान् अभिप्रेतान् विश्वास्यांश्च गुणान्वितान् ददौ अश्वपतिः शीघ्रं भरताय अनुयायिनः। ऐरावतान् ऐन्द्रशिरान् नागान् वै प्रियदर्शनान् करान् शीघ्रान् सुसंयुक्तान् मातुलः अस्मै धनं ददौ। स दत्तं कैकेयेन्द्रेण धनं तत् न अभ्यनन्दत। भरतः कैकेयी पुत्रः गमनत्वरया तदा बभूव हि अस्य हृदये चिन्ता सुमहती तदा। त्वरया चापि दूतानां स्वप्नस्यापि च दर्शनं। स्ववेश्म अभ्यतिक्रम्य नरनाग अश्वसङ्कुलं प्रपेदे सुमः श्रीमान् राजमार्गम् अनुत्तमम्। अभ्यतीत्य
ततो अपश्यत् अन्तःपुरम् अनुत्तमं ततस्तद् भरतः श्रीमान् आविवेश अनिवारितः स मातामहम् आपृच्छ्य मातुलं च युताजितं रथम् आरुह्य भरतः शत्रुघ्नसहितः ययौ रथान् मण्डलचक्रांश योजयित्वा परशतम् उष्ट्रगः अश्वकरैः भृत्या भरतं यान्तम् अन्वयुः बलेन गुप्तः भरतः महात्मा सः आर्यकस्य आत्मसमैः अमात्यैः आदाय शत्रुघ्नमपेतशत्रुः गृहात् ययौ सिद्ध इव इन्द्रलोकात्। इतिहासे श्रीमद्रामायणे वाल्मीकि आदिकाव्ये अयोध्याकाण्डे 7तमः सर्गः। सीतारामाभ्यां नमः।